चित्रं देवानामुदकादनी कञ्चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राच्या वा पृथिवी अन्तरिक्षं सूर्य आत्मा जगदस्तस्थुषश्च सूर्यो देवीमुषसं रोचमाना मर्यो न योषा वक्षेति पश्चात् यत्रानरो देवयन्तो युगानि वितन्वते प्रतिभद्राय भद्रं भद्रा अश्वा हरितसूर्यस्य दद्रा एतद्वा अनुमाद्य आसः नमस्यन्तो दिव आपृष्टमस्तु परिद्यावा पृथिवी यन्ति सद्यः तत्सूर्यस्य देवत्वं तन्महित्वं मध्याकर्तुर्विदधन्तं च भार यदेदयुक्तहरितसहस्राद्रात्रेवासस्तनुते सिमस्मै तन्मित्रस्य वरुणस्याभिचक्षे सूर्यो रूपं कृते द्यौरुपस्थे अनन्तमन्यदृशलस्य पादकृष्णमन्यद्धरितस्तम्भरन्ते अद्यादेवा उदिता सूर्यस्य निरंहत प्रभृता निरभज्यात् तन्नो मित्रो वरुणो मामहन्तामदितिस्सिन्धु पृथिवी उदद्यौः अग्निमीरे पुरोहितं यज्ञस्य देवमृत्विदम् होतारं रत्नधातमम् अग्निः पूर्वेभिर्षिभिर्द्योनुरनैरुता स देवान् एह वक्षति अग्निना आरयिमश्नवत्पोषमेव दिवे दिवे यशसं वीरवत्तमम् अग्नेयै यज्ञमध्वरं विश्वतः परिपूरसे स इद्देवेषु गच्छति अग्निर्होता कविक्रतुश्चत्यश्चित्रश्च वस्तमः देवो देवेभिरागमत यदङ्गदाशुषे त्वमग्ने भद्रं करिष्यसि तवेतत्सत्यमङ्गिरः उपस्वाग्ने दिवे दिवे दोषा उपस्तरिधिया वयं नमो भरन्त एवसि राजन्तमध्वराणा गोवामृतस्य देदिविं वर्धमानं स्वेदमे स नः पितेव सूनवेऽग्ने एतुपायनो भव सतस्वाजस्वस्तगे स्वस्ति नो मिमीतामश्विना भग स्वस्ति देव्यदितिरनर्वणाः स्वस्ति पूषा असुरो दधातु न स्वस्त्यद्यावा पृथिवी सुतेतुना स्वस्तये वायुमुपप्रवामहै सोमं स्वस्ति भुवनस्य यस्पतिः बृहस्पतिं सर्वगणं स्वस्तये स्वस्तय आदित्यासो भवन्तु नः विश्वे देवानो अद्य स्वस्तये वैश्वानरो वसुरग्निः स्वस्तये देवा अवन्त्रिभव स्वस्तये स्वस्ति नो रुद्रपार्श्वं हसः स्वस्ति मित्रावरुणा स्वस्ति पत्तिरेवती स्वस्ति न इन्द्रश्चाग्निश्च स्वस्ति नो अदिते गृहे स्वस्ति पन्थामनुचरेम सूर्या चन्द्रमसा आविवा पुनर्दधता घृता जानता सङ्गमे मही ये देवानां यज्ञियानां मनो यत्र अमृता आर्यज्ञाः तेनो ओरासन्ता मुरुगाय मध्ययूयं पाद स्वस्तिभिः